सर्वे सारस्वतोपासकाः संस्कृतरसिकाश्च सादरं वन्दनम्। लीलासागरकेशवः सुखकरः तीर्थे प्रपासे मुदा लीलाताण्डवपण्डितश्च जलधेर्नीरैः समाराध्यते वेलालोलसत्समुद्रगभीरो गर्जंश्च द्वारे स्थितो भाति श्रीयुतसोमनाथ इति पुतो विश्वविद्यालयः। हरेः च हरस्य च पवित्र दिव्यभूमौ सुस्थितः श्रीसोमनाथ संस्कृतविश्वविद्यालयः अस्मिन् वर्षे शैक्षणिक गुणोत्कर्ष वर्षस्य आयोजनं कुर्वाणः। एतस्य एव प्रकल्पः साक्षात्कारधारा इति। अद्य अस्माकं साक्षात्कारधारायाम् उपस्थिताः विद्वांसः प्रोफेसर मधुकेश्वर भट्ट महोदयाः अहं हार्दं स्वागतं करोमि। भवतामपि स्वागतम् अहं व्याहरामि। एतेषां नामधेयमात्रेण एव परिचयं भवति, परन्तु अधुनापि केन्द्रीय संस्कृत विश्वविद्यालये प्रोग्राम डायरेक्टर रूपेण सेवारताः सन्ति। गुरवः अस्माकं काश्चन जिज्ञासाः सन्ति, प्रश्नरूपेण तान् प्रस्तौमि। अवश्य। अद्यावधि पर्यन्तं संस्कृत सेवारताः इति संस्कृत विश्वे सर्वेपि जानन्ति। अतः अस्माकं प्रथमा जिज्ञासा यद् विश्वविद्यालयस्य गुणवत्तायै अत्र भवतां का अवधारणा? कस्यापि विश्वविद्यालयस्य उन्नतिः कदा भवति इति चेत् अत्र त्रयस्तम्भाः सन्ति। स्वाध्याय, शोधः, शिक्षणं चेत्। स्वाध्यायः निरन्तरं पाठप्रवचनादिकं यस्मिन् विश्वविद्यालये सम्यक् प्रवर्तते तदा तस्य विश्वविद्यालयस्य उन्नतिः अवश्यं भवति। एवं द्वितीयः शोधः। शोधः प्रमुखांशः वर्तते, विश्वविद्यालयस्य मूलाधारः वर्तते। अधुना वयं परिशीलयामः, भारतीय ज्ञानपरम्पराम् अधिकृत्य शोधाः प्रवर्तमानाः सन्ति। अस्माकं दायित्वं सर्वेषां संस्कृत विश्वविद्यालयानाम् अपि दायित्वं वर्धितमस्ति। यतः संस्कृतं ज्ञानस्य अपि च विज्ञानस्य आगरः विद्यते। तत्र बहवः वैज्ञानिकाः विषयाः अपि सन्ति, एवमेव सामाजिकविषयाः अपि वर्तन्ते। ज्ञानस्य मूलाधारः संस्कृतभाषा विद्यते। अतः अस्माकं दायित्वम् अधुना वर्धितमस्ति। केवलं स्वाध्यायः अथवा प्रवचनं च न सिद्ध्यते, तेन सह शोधोऽपि अपेक्षितः वर्तते। संस्कृत शास्त्रेषु, संस्कृत काव्येषु, संस्कृत एवमेव पुराणेषु अस्माकं यावन्ति अत्र शास्त्राणि वर्तन्ते अथवा यावन्तः विषयाः सन्ति तेषु विषयेषु अस्माकं गहन शोधः अपेक्षितः। यतोहि शोधः अधुना किं विद्यते चेत् शोधस्य किमपि मूल्यरूपेण तत् प्रदर्शनीयं भवति, अन्यथा स च शोधः इति न गण्यते। तेन शोधकारणेन कश्चन विषयः समाजाय उपकारकः स्यात् अथवा विश्वविद्यालयस्य कृते उपकारकः स्यात्। अतः तादृशः शोधः करणीयः। विश्वविद्यालयस्य इदं दायित्वं वर्तते, शोधे अस्माकम् अभिनिवेशः स्यात्, शोधे लक्ष्यम् अधिकं स्यात्। एवञ्च स्वाध्यायः, शोधः, एवमेव शिक्षणकार्यक्रमोऽपि प्रवचनम् इति उच्यते। प्रवचनकार्यक्रमोऽपि अतीव अपेक्षितः। यतः छात्राः आगच्छन्ति, कक्षां प्रति आगच्छन्ति, तान् यदि सम्यक् वयं बोधयामः तदैव ते शोधविषये वा अथवा समाजे वा ते उन्नतस्थानं प्राप्तुं शक्नुवन्ति। यदि पाठनं यत्र न भवति विषयस्य अवगमनमपि भवितुं नार्हति। अतः एतत् त्रितयमपि विश्वविद्यालये अतीव अपेक्षितं विद्यते। स्वाध्यायोऽपि अपेक्षितः, शोधोऽपि अपेक्षितः, एवमेव शिक्षणमपि अपेक्षितम्। एतत् त्रितयं यस्मिन् विश्वविद्यालये अथवा यत्र प्रवर्तते सम्यक्, अवश्यं स च विश्वविद्यालयः उन्नतस्थानम् अवश्यं प्रविशति इति अहं भावयामि। स्तम्भरूपेण एते आधारस्तम्भाः इति वक्तुं शक्यते। यतोहि स्वाध्याये छात्राः अपेक्षिताः वर्तन्ते। यदि स्वाध्यायः सर्वदा प्रवर्तते, यत्र शिक्षणं भवति तत्र अवश्यं छात्राः अपि आकर्षिताः एव भवन्ति। यत्र अधुना किं विद्यते चेत् यत्र ज्ञानं लभ्यते तत्र अवश्यं छात्राः प्रविशन्ति। अस्माकं काचित् धारणा वर्तते, छात्राः न आगच्छन्ति अतः वयं न पाठयामः इति चिन्तयामः। तथा नास्ति। एकः छात्रो वा भवतु अथवा 5 छात्राः वा भवन्तु, तत्र कश्चन सम्यक्तया शोधं कुर्यात्। यः आगच्छति तं यदि शिक्षणं वयम् अथवा पाठनं यदि सम्यक्तया करिष्यामः, तेषु एव कश्चन उन्नतस्थानं गच्छेत्। अपि च एते शिक्षणे अपि अस्माकं किञ्चित् आधुनिकपद्धत्याः अपि समावेशः अपेक्षितः। न केवलं पारम्परिकपद्धत्या अस्माभिः संस्कृतविश्वविद्यालयेषु पठनपाठनं च प्रवर्तते, तेन सह आधुनिकविषयाणामपि तत्र समावेशः अवश्यं भवेत्। अन्यथा अधुना कश्चन छात्रः विश्वविद्यालयं प्रविशति, तत्र टेक्निकल् विषयं जानीयात्, क्वचित् सङ्गणकविषयं सः जानीयात्, तेन सह आधुनिकविषयाः ये वर्तन्ते, यथा एड्मिनिस्ट्रेशन्
अड्मिनिस्ट्रेटिव् मध्ये सः गच्छेत्। यतोहि तत्र अस्माकं विश्वविद्यालयस्य अधिकं दायित्वं विद्यते। तस्य छात्रस्य अवकाशः बहुत्र भवेत्। एकत्र केवलम् अध्यापने एव तस्य अवकाशः न स्यात्। अन्येषु विषयेषु अपि तस्य मार्गः प्रशस्तः करणीयः विद्यते। अस्माकं दायित्वं विद्यते। अतः एतत् त्रितयमपि स्वाध्यायः, शोधः, शिक्षणम्, एतत् त्रितयम् अतीव अपेक्षितमिति अहं भावयामि। अन्यच्च गुरवः वर्तमान समयं संवीक्ष्य संस्कृतस्य अधिकाधिकं प्रचारप्रसाराय किं मतम्? न अवश्यं संस्कृतस्य प्रचारः प्रसारश्च अवश्यं क्रियमाणः वर्तते। तेन सह गुणवत्तायाः वर्धनमपि अपेक्षितं। यतोहि यावत्पर्यन्तं गुणवत्तायाः वर्धनं न भवति तदा वयं सम्यक्तया समाजे तस्य उपस्थापनं कर्तुं न शक्नुमः। यथा वयम् एकं विषयं सम्यक्तया यदि जानीमः, यथा इदानीम् उदाहरणार्थं मोबैल् वर्तते, मोबैल् स्वरूपं सम्यक्तया यः जानाति अथवा तस्य आपरेटिंग् सिस्टम् यः जानाति सम्यक्तया सः अन्यान् बोधयितुं शक्नोति। यावत्पर्यन्तं स एव तस्य आपरेटिंग् सिस्टम् वा तस्य यदि न जानाति सः उपस्थापनमपि कर्तुं न शक्नोति। अतः संस्कृतस्य दायित्वम् अस्माकं दायित्वम् अस्ति। आदौ अस्माभिः सम्यक्तया तस्य तलस्पर्शिज्ञानम् अस्माभिः कर्तव्यं विद्यते। अपि च एतत् दायित्वमपि अधुना वर्धितमस्ति। यतोहि सर्वत्र अधुना वयं परिशीलयामः संस्कृतस्य प्रचारः प्रसारः जायमानः वर्तते, किन्तु तेन सह गुणवत्तायाः वर्धनमपि अपेक्षितं। वयम् अन्यस्मिन् क्षेत्रेपि अस्माकं प्रवेशः स्यात्। अन्यथा एकस्मिन्नेव क्षेत्रे यदि भविष्यामः तदा तत्र किम् इति चेत् एकस्मिन् कोणे एव वयं भवामः, सर्वत्र प्रसारः न भवति। अतः तेन संस्कृतज्ञानेन सह अन्यं विषयं यदि अन्यस्य विषयस्यापि यदि अध्ययनं वा अध्यापनं वा वयं करिष्यामः तदा छात्राणामपि अवबोधः भवति। तेषां मनसि अपि आयाति इदमपि क्षेत्रं विद्यते, वयं गन्तुं शक्नुमः इति अभिज्ञा भवति। अतः एतत् अतीव अपेक्षितं वर्तते। यथा इदानीं मैनेज्मेंट वर्तते, स्ट्रेस् मैनेज्मेंट, मानसिकस्वास्थ्यता विषये। अस्माकं मानसिकस्वास्थ्यतायाः विषये संस्कृतमन्तर अथवा संस्कृतशास्त्रमन्तर अन्येषु विषयेषु तादृशज्ञानराशि नोपलभ्यते। यथा इदानीं भगवद्गीता भवतु अथवा रामायणम्, अस्माकं सर्वाणि शास्त्राणि मानसिकस्वास्थ्यमधिकृत्य एव प्रवर्तते। प्रातरुत्थाय अस्माकं कार्यक्रमः मानसिकस्वास्थ्यानुसारेणैव प्रवर्तते। अतः तद्विषयं वयम् आधुनिक मैनेज्मेंट विषये, प्रबन्धनविषये अस्माकं प्रवेशः भवति। कथं भवितुमर्हति, समायोजनं भवितुमर्हति इति छात्रान् वयं बोधयामः, तदा छात्राः अपि क्वचित् तेषाम् अवसरः भवति, अयमपि अंशः विद्यते, अत्र वयम् अस्माकं प्रवेशः भवितुम् अर्हति इति तेषां मनसि काचित् धारणा आयाति। अन्यथा वयं केवलं भगवद्गीतां पाठयामः, सत्यं भगवद्गीतां पाठयामः, तेन सह अयमपि अंशः यदि पाठ्यते चेत् तदा तेषां धारणा अपि भिन्ना भवति। न केवलं पूजा विषये अथवा पूजापाठनस्य विषये अथवा पौरोहित्यस्य विषये अयं विषयः नास्ति, केवलं संस्कृतपण्डितानां कृते अयं नास्ति, ते समाजोपयोगिनः विषयाः अपि अत्र वर्तन्ते इति तेषां मनसि धारणा। अतः एतद् अतीव अपेक्षितं विद्यते। अग्रिमः प्रश्नः एतद् आधारीकृत्य एव, यद् अधुना प्रायः सर्वेषु विश्वविद्यालयेषु भारतीय ज्ञान परंपरा इति शब्दः श्रूयते, परन्तु भारतीय ज्ञान परंपरा इति केवलं शास्त्र अध्ययनम् अपि च तावत्पर्यन्तः सीमितः एव अर्थः इति नास्ति। अतः भारतीय ज्ञान परंपरायां अयं शब्दस्य यो अर्थः तद् कथं ज्ञातव्यम्? अवश्यं, यतोहि भारतीय ज्ञान परंपरा इति केवल शास्त्रज्ञानम् इत्यर्थः नास्ति। अस्माकं एतत् न केवलं संस्कृत इति न, भारतीय भाषासु अपि एवमेव भारतस्य विविधकोणेषु विद्या, पारम्परिकविद्याः, अधुना ग्रामीणप्रदेशं यदि वयं गच्छामः तत्र उदरवेदना आगच्छति चेत् किञ्चित् औषधं स्वीकृत्य सः यच्छति कश्चन, सः तत्र शास्त्रमपि न जानाति किन्तु तादृशीं विद्यां सः जानाति। इयं परंपरा वर्तते। केवलं शास्त्रेणैव सा परंपरा इति तात्पर्यं न, ते शास्त्रेपि वर्तते, किन्तु
सामान्य भारतीय भारतस्य सर्वेषु प्रदेशेषु यत् ज्ञानं यद् लभ्यते सामान्य विषय ज्ञानम् इत्यस्य तात्पर्यमिदमेव समाजोपयोगि ज्ञानम् अपेक्षितं समाजस्य कृते यः यद्यद् उपयोगी वर्तते तत् सर्वमपि ज्ञानं भवितुम् अर्हति अतः तादृशज्ञानम् अस्माभिः ज्ञातव्यं वर्तते यथा एकम् उदाहरणं वक्तव्यं चेत् तमिळुनाड्ये राज्ये वर्तते एकनाथ टेम्पल् मन्दिरम् अस्ति एकशिलामन्दिरम् वर्तते सोमनाथमन्दिरं वर्तते तत् सोमनाथमन्दिरस्य निर्माणं कथं कृतं स्यात् तस्य ज्ञानं यतोहि तस्मिन् काले अधुना आधुनिक वैज्ञानिक यन्त्राणि नासन् तथापि तस्य मन्दिरस्य निर्माणं कृतं मन्दिरस्य अपि च कथं तत्र एकस्य उपरि तत्र कथं संयोजनं प्रस्तराणां कथं संयोजनम् एतदपि एकं वैज्ञानिकः अंशः वर्तते एवमेव तत्र एकनाथमन्दिरेपि एकशिलामन्दिरं कथं तस्य शिलायाः समारोपणं कथं कृतम् अयमपि वैज्ञानिकः अंशः विद्यते एवमेव अस्माकं मन्दिरस्य पार्श्वे अथवा के अंशाः भवेयुः के वृक्षाः संस्थाप्यन्ते एते सर्वेपि तत्र वैज्ञानिकः अंशाः सन्ति तत्र कारणं किं कथम् एते वृक्षाः स्थापनीयाः एते अंशाः यदि वयं जानीमः इयमेव ज्ञानपरम्परा विद्यते पृथक्तया ज्ञानमित्युक्ते तत्र अभिगमनस्य अथवा समाजोपयोगी अंशः यत्र लभ्यते तत् सर्वमपि ज्ञानशब्देन व्यपदिश्यते अतः न केवलं तत्तु शास्त्रपुस्तकेषु एव अथवा शास्त्रेषु एव वर्तन्ते इति न तत्रापि वर्तन्ते अपि च सामाजिकपद्धतौ ये अंशाः आगताः ते सर्वेपि क्वचित् आधारीकृत्य कञ्चन अंशम् आधारीकृत्यैव ते अंशाः अत्र आगताः सन्ति अतः ते अंशाः अस्माभिः उपस्थापनीयाः सम्यक् ज्ञातव्याः सन्ति यथा इदानीं चाणक्यस्य अर्थशास्त्रे विद्यते सः अर्थशास्त्रे कथं वर्णयति चेत् अस्माकं सीमाक्षेत्रेषु के वृक्षाः भवेयुः कण्टकाकीर्णवृक्षाः किमर्थं कण्टकाकीर्णवृक्षाः इति चेत् अन्ये अत्र मृगाः ये वर्तन्ते अस्मिन् प्रदेशे नागच्छेयुः अथवा अन्ये साक्षात् अत्र न प्रविशेयुः इति धिया कण्टकाकीर्णवृक्षाः स्थापनीयाः मध्ये के वृक्षाः स्थापनीयाः उद्यानक्रमः कथं भवेत् गृहनिर्माणं कथं भवेत् कुत्र भवेत् इत्यादिकं वर्णयति वास्तुशास्त्रानुसारेण गृहस्य निर्माणं कुत्र भवेत् इत्यादिकम् एते अंशाः अस्मिन् कालेपि अपेक्षितः अग्रेपि अपेक्षितः अंशः यतोहि एतादृशनिर्माणेन किं भवति किं सिद्ध्यति यतोहि कश्चन गृहस्य निर्माणार्थं लघुक्षेत्रं भवति तस्मिन् लघुक्षेत्रे एव भवनं निर्मातव्यं कथं भवनं कुत्र के अंशाः भवेयुः वास्तु इत्युक्ते अस्माकं वासार्थं ये उपयोगार्थं ये अंशाः वर्तन्ते कुत्र सम्यक्तया स्थापनीयाः तदेव वास्तुशास्त्रं विद्यते यथा इदानीं तत्रैव आसन्दाः कुत्रापि वयम् असङ्कीर्णतया स्थापयितुं शक्नुमः अत्रैव किमर्थं स्थापितः द्रष्टुम् अपि सम्यक् भवेत् उपवेशनार्थमपि सम्यक् भवेत् एवमेव वास्तुशास्त्रं गृहमपि के अंशाः इदानीं स्नानगृहं कुत्र भवेत् तदनन्तरं पाकगृहं कुत्र भवेत् अत्र अस्माकं सविधे भवेत् यत्र उपवेशनं भवति तत्रैव पाकगृहं भवति चेत् गमनागमने सुकरं स्यात् इति अंशाः ते स्थापिताः वर्तन्ते एतान् अंशान् समीकृत्य किञ्चित् शास्त्रं निर्मितम् अतः तेन एतद् अस्माभिः समाजस्य कृते वक्तव्यं वर्तते एवं शास्त्रं केवलं तत्र नास्ति एते अंशाः तत्र विद्यन्ते इति यदि वर्णयामः अवश्यं स्वीकुर्वन्ति जनाः अपि स्वीकुर्वन्ति वयमपि यथा इदानीम् इंजिनियरिङ्ग् क्षेत्रं विद्यते तत्र एतादृशं यदि वयं वास्तुरीत्या यदि गृहं निर्माय अथवा मॉडेल् निर्माय यदि यदि यच्छामश्चेत् तद् अवश्यं ते स्वीकुर्वन्ति न स्वीकुर्वन्ति इति न अवश्यं किन्तु तादृशं मॉडेल् अस्माभिः अस्माकं दायित्वं विद्यते निर्माय दातव्यमस्ति अतः शास्त्रेषु यत् प्राचीनत्वं वर्तते तत्र आधुनिक समयानुसारं तथा कथनं सम्मेलनं भवति इति एव वक्तुं शक्यते यतोहि इदानीं कथं वर्तते इति चेत् वयमेव अस्माकं पितामहस्य काले यादृशः अंशः आसीत् तादृशम् अंशं यदि वयं ज्ञातुं न शक्नुमः तस्मिन् काले तादृशः व्यवहारः आसीत् किन्तु कालस्य परिवर्तनं भवति कालस्य ज्ञानस्यापि परिवर्तनं भवति ततः तत्तद् युगानुगुणम् अस्माभिः वर्तितव्यं वर्तते यदि युगानुगुणम् अस्माकं अस्माकं वर्तनं न भवति चेत् तत्तु समाजः न स्वीकरोति यदि वयं पूर्वे इदानीं यथा पुराकाले 10 किलोमीटर्स् पद्भ्यां गच्छन्ति स्म
जनाः अधुनापि यदि व्यवस्था कल्पिता चेत् व्यवस्थायाः उपयोगः अस्माभिः कर्तव्यः। अतः तेन सह यतोहि समाजस्य परिवर्तनं भवति। यथा इदानीम् अधुना यः समाजः वर्तते आगामिकाले स च समाजः इतोपि तस्य परिवर्तनम् अवश्यं भवति। अग्रिमकाले किं भवेत् इति वयं ज्ञातुं न शक्नुमः। अवश्यं परिवर्तनं तु अवश्यं भवति। तत्तत् कालानुगुणम् अस्माभिरपि परिवर्तनं कर्तव्यं। यथा अधुनापि मोबैल् वर्तते। अस्माकं बाल्यकाले मोबैल् कुत्र अस्माभिर्दृष्टम् अधुना तु तत् अनिवार्यं वर्तते। तद्विना अस्माकं तृणमपि न चलति तादृशः अंशः जातः। तेन विना वयम् इदानीं किमपि कार्यमेव कर्तुं न शक्नुमः। तादृशी स्थितिर्भवति। अतः युगानुगुणम् अस्माभिः परिवर्तते। अतः तत्र यथा अस्माकम् इदानीं यत्र वयमपि न जानीमः किन्तु तदनन्तरं तु अध्ययनं कृत्वा अस्माभिः इदानीम् अधीत्य तस्य सञ्चालनं करिष्यामः। एवमेव अस्माभिः संस्कृतशास्त्रमधीत्य तस्य युगानुगुणम् अत्र अस्य समावेशः अस्माभिः कर्तव्यः। अन्यथा यत् प्राचीनं यदुक्तं तदेव तथैव यदि वदिष्यामः समाजस्य कृते स्वीकारे कश्चन क्लेशः समाजेन अनुभूयते। अतः अस्मत् समाजस्य कृते यदपेक्षितं तद् दातव्यम्। अन्तिमः प्रश्नः श्री सोमनाथ संस्कृत विश्वविद्यालयं प्रति अत्र भवतां का भावना? न अवश्यं तत्र माननीय कुलपतयः कुलसचिवाश्च बहु सम्यक्तया कार्यं निर्वर्तयन्तः सन्ति। एवमेव सोमनाथस्य कृपा वर्तते। यतोहि सोमनाथस्य मन्दिरं दृष्ट्वा अतीव सन्तोषः जायते। एवमेव परिसरोपि बहु सम्यक्तया वर्तते। यतोहि छात्राः सर्वदा अत्रैव भवन्ति। छात्रावासोऽपि वर्तते। एवमेव अतिथिगृहम् अपि च शैक्षणिकभवनं पठनपाठनं च सम्यक्तया प्रवर्तते इति श्रुतम्। अतः अवश्यं यतोहि एतादृशः विश्वविद्यालयः महती परम्परा वर्तते अस्य विश्वविद्यालयस्य। अतः विश्वविद्यालये अवश्यं अग्रे यतोहि A+ श्रेण्या समाविष्टः अयं विश्वविद्यालयः। अतः उत्तरोत्तरम् इतोपि वर्धते इति अहम् आशासे। अपि च विश्वविद्यालयस्य कुलपतीनां कृते कुलसचिवान् अपि च ये आचार्याः ये सन्ति तेषामपि महत् योगदानमस्ति अस्य विश्वविद्यालयस्य परोन्नते। तेषां समेषामपि धन्यवादम् अहं व्याहरामि। सर्वेषां कृते भवतां कुलपतीनां कुलसचिवानां अपि च भवताम् अपि च अन्ये ये अधिकारिणः वर्तन्ते अपि च सोमनाथविश्वविद्यालयस्य कर्मचारिणः वर्तन्ते तेषां समेषामपि अहं धन्यवादः।